श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। अन्तर्ज्योतिः किमपि यमिनामञ्जनं योगदृष्टेः चिन्तारत्नं सुलभमिह नः सिद्धिमोक्षानुरूपम् दीनानाथव्यसनशमनं दैवतं दैवतानां दिव्यं चक्षुश्रुतिपरिषदां दृश्यते रङ्गमध्ये। अन्तर्ज्योतिः किमपि यमिनामञ्जनं योगदृष्टेः चिन्तारत्नं सुलभमिह नः सिद्धिमोक्षानुरूपम् दीनानाथव्यसनशमनं दैवतं दैवतानां दिव्यं चक्षुश्रुतिपरिषदां दृश्यते रङ्गमध्ये। वेलातीतश्रुतिपरिमलं वेधसां मौलिसेव्यम् प्रादुर्भूतं कनकसरितः सैकते हंसजुष्टे लक्ष्मीभूम्योः करसरसिजैर्लालितं रङ्गभर्तुः पादाम्भोजं प्रतिफलति मे भावना दीर्घिकायाम्। चित्राकारां कटकरुचिभिश्चारुवृत्तानुपूर्वां काले दूत्यद्रुततरगतिं कान्तिलीलाकलाचीं जानुच्छाया द्विगुणसुभगां रङ्गभर्तुर्मदात्मा जङ्घां दृष्ट्वा जननपदवी जाङ्घिकत्वं जहाति। कामारामस्थिरकदलिका स्तम्भसम्भावनीयं क्षौमाश्लिष्टं किमपि कमला भूमिनीलोपधानं न्यञ्चत्काञ्चीकिरणरुचिरं निर्विशत्यूरुयुग्मं लावण्यौघद्वयमिव मतिर्मामिकारङ्गयूनः। सम्प्रीणाति प्रतिकलमसौ मानसं मे सुजाता गम्भीरत्वात् क्वचन समये गूढनिक्षिप्तविश्वा नालीकेन स्फुरितरजसा वेधसो निर्मिमाणा रम्या वर्तद्युतिसहचरी रङ्गनाथस्य नाभिः। श्रीवत्सेन प्रथितविभवं श्रीपदन्यासधन्यं मध्यं बाह्वोर्मणिवररुचारञ्जितं रङ्गधाम्नः सान्द्रच्छायं तरुणतुलसी चित्रया वैजयन्त्या सन्तापं मे शमयति धियश्चन्द्रिकोदारहारम्। एकं लीलोपहितमितरं बाहुमाजानुलम्बं प्राप्तारङ्गे शयितुरखिलप्रार्थनापारिजातं दृप्ता सेयं दृढनियमिता रश्मिभिर्भूषणानां चिन्ताहस्तिन्यनुभवति मे चित्रमालानयन्त्रम्। साभिप्रायस्मितविकसितं चारुबिम्बाधरोष्ठं दुःखापाय प्रणयिनि जने दूरदत्ताभिमुख्यं कान्तं वक्त्रं कनकतिलकालङ्कृतं रङ्गभर्तुः स्वान्ते गाढं विलगति मम स्वागतोदारनेत्रम्। माल्यैरन्तस्थिरपरिमलैर्वल्लभास्पर्शमान्यैः कुप्यचोलीवचनकुटिलैः कुन्तलैः श्लिष्टमूले
रत्नापीडद्युतिशबलिते रङ्गभर्तुः किरीटे राजन्वत्यस्थितिमधिगता वृत्तयश्चेतसो मे पादाम्भोजं स्पृशति भजते रङ्गनाथस्य जङ्घाम् ऊरुद्वन्द्वे विलगति शनैरूर्ध्वमभ्येति नाभिम् वक्षस्यास्ते वलति भुजयोर्मामिकेयं मनीषा वक्त्राभिक्यां पिबति वहते वासनां मौलिबन्धे कान्तोदारैरयमिह भुजैः कङ्कणज्याकिणाङ्कैः लक्ष्मीधाम्नः पृथुलपरिघैर्लक्षिता भीतिहेतिः अग्रे किञ्चिद् भुजगशयनः स्वात्मनैवात्मनः सन् मध्ये रङ्गं मम च हृदये वर्तते सावरोधः कान्तोदारैरयमिह भुजैः कङ्कणज्याकिणाङ्कैः लक्ष्मीधाम्नः पृथुलपरिघैर्लक्षिता भीतिहेतिः अग्रे किञ्चिद् भुजगशयनः स्वात्मनैवात्मनः सन् मध्ये रङ्गं मम च हृदये वर्तते सावरोधः रङ्गास्थाने रसिकमहिते रञ्जिताशेषचित्ते विद्वत्सेवा विमलमनसा वेङ्कटेशेन क्लुप्तम् अक्लेशेन प्रणिहितधिया मारुरुक्षोरवस्थाम् भक्तिं गाढां दिशतु भगवद्ध्यानसोपानमेतत् रङ्गास्थाने रसिकमहिते रञ्जिताशेषचित्ते विद्वत्सेवा विमलमनसा वेङ्कटेशेन क्लुप्तम् अक्लेशेन प्रणिहितधिया मारुरुक्षोरवस्थाम् भक्तिं गाढां दिशतु भगवद्ध्यानसोपानमेतत् कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः।